अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गवऋषिः अनुष्ठुप् श्रीलक्ष्मीनारायणो देवता ॐ बीजं नमः शक्तिः नारायणायेति कीलकं श्रीलक्ष्मीनारायण प्रीत्यर्थे जपे विनियोगः अथ ध्यानम् उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम् त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्मां कुशशिखरदलं कर्णिकाभूतमेरुम् तत्रस्थं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि सन्ततं चिन्तयामि ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः धाम ध्यानं नारायणः परः नारायणपरो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षं नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तः तेजः चन्द्रो नारायणो महः वह्नेर्नारायणः साक्षन्नारायण नमोस्तु ते नारायण उपास्य स्याद्गुरोर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् सेव्यो शुद्धो नारायण नमोऽस्तु ते हरिः ॐ नारायणत्वमेवासि दहराख्ये हृदि स्थितः प्रेरकः त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन् विश्वं त्वयैव परिकल्पितम् त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्थो भावनात्मकः साध्य सर्वथा सर्वदा विभो पापि नामहमेवाग्र्यो त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात्तव दयाळुत आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यः कोऽत्र पापीभ्यस्त्रातास्ति जगती तले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परम् यः पठेशृणुयान् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत् कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा ये संकलिता स्त्रोत्र कामफल लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जप् पादिकं कुर्यादेतत् शुभं सर्वान् कामान् अवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मान् सर्व प्रयत्नेन गोपयेत्सधये सुधीः यत्रैतत्पुस्तकं तिष्ठे लक्ष्मी नारायणात्मकं भूतपैशाच वेतालभयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत्सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयम् सर्वथा सर्वदा सत्यं सुधीः गोपना साधनाल्लोके धन्यो भवति तत्त्वतः इत्यत् अथर्वणरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्